श्रीकालिका स्तोत्रम् अस्य श्रीकालिकार्गळास्तोत्रस्य भैरव ऋषिरनुष्टुप्छन्दः श्रीकालिकादेवता मम सर्वसिद्धिसाधने विनियोगः ॐ नमस्ते कालिके देवी आद्यबीजत्रयप्रिये वशमानय मे नित्यं सर्वेषां प्राणिनां सदा कूर्चयुग्मं ललाटे ला च स्थातुमेषववाहिना सर्वसौभाग्यसिद्धिं च देही दक्षिणकालिके बीजयुग्मं भ्रूयुगे मुण्डमालिनी कन्दर्परूपं मे देहि महाकालस्य गेहिनी दक्षिणे कालिके नित्ये पितृकाननवासिनी नेत्रयुग्मं च मे देहि ज्योतिरालेपनं महत् श्रवणे च पुनर्लज्जाबीजयुग्मं मनोहरं महाश्रुतिधरत्वं च मे देहि मुक्तकुन्तले ह्रीं ह्रीं बीजद्वयं देवि पातु नासा पुटे मम देहि नानाविधिमह्यं सुगन्धिं त्वं दिगम्बरे पुनस्त्री बीजप्रथमं दन्तोष्ठरसनादिकं गद्यपद्यमयीं वाजीं काव्यशास्त्राब्द्यलङ्कृताम् अष्टादशपुराणानां स्मृतीनां घोरचण्डिके कविता सिद्दिलहरीं मम जिह्वां निवेशय वह्निजाया महादेवी घण्टिकायां स्थिरा भव देहि मे परमेशानि बुद्धिसिद्धिरसायकं तूर्याक्षरी चित्स्वरूपा कालिकामन्त्रसिद्धिदा सा च तिष्ठतु हृत्पद्मे हृदयानन्दरूपिणी षडक्षरी महाकाळी चण्डकाली शुचिस्मिता रक्तासिनीघोरद्रंष्ट्रा भुजयुग्मे सदावतु सप्त महाकाली महाकालरतोद्यता स्तनयुग्मे सूर्यकर्णो नरमुण्डसुकुन्तला तिष्ठस्व देवी अष्टाक्षरी शुभप्रदा पुत्रपौत्र कळत्रादिसुहैर्मित्राणि देहि मे महाकाली, महाकालप्रिया सदा नाभौ तिष्ठतु कल्याणि श्मशानलयवासिनी चतुर्दशार्णवाया च जयकाली सुलोचना लिङ्गमध्ये च तिष्ठस्व रेतस्विनी ममाङ्गके गुह्यमध्ये गुह्यकाली मम तिष्ठकुलाङ्गने सर्वाङ्गे भद्रकाली च तिष्ठ मे परमात्मिके कालिपादयुगे तिष्ठा मम सर्वमुखे शिवे कपालिनीचया शक्तिः खड्गमुण्डधरा शिवा पादद्वयाङ्गुलीष्वङ्गे तिष्ठस्वापापनाशिनी कुल्ला देवी मुक्तकेशी रोमकूपेषु वै मम तिष्ठतु उत्तमाङ्गे च कुरुकुल्ला महेश्वरी विरोधिनी विरोधे च मम तिष्ठतु शङ्करी विप्रचित्ते महेशानि मुण्डधारिणी तिष्ठ मां मार्गे दुर्मार्गगमने उग्रा तिष्ठतु सर्वदा प्रभादिक्षु विदिक्षु मां दीप्ताम् दीप्तं करोतु नीला शक्तिश्च पाताळे घना चाकाशमण्डले पातु शक्तिर्बलाकामे भुवं मे भुवनेश्वरी मात्रा मम कुले पातु मुद्रा तिष्ठतु मन्दिरे मिता मे योगिनी या च तथा मित्रकुलप्रदा सा मे तिष्ठतु देवेशी पृथिव्यां दैत्यदारिणी ब्राह्मी ब्रह्मकुले तिष्ठ मम सर्वार्थदायिनी नारायणी विष्णुमाया मोक्षद्वारे च मे माहेश्वरी वृषारूढा काशिकापुरवासिनी शिवतां देहि चामुण्डे चानघे कौमारी च चा कुमाराणां रक्षार्थं तिष्ठमे सदा अपराजिता विश्वरूपा जये तिष्ठस्वभाविनी वाराहि वेदरूपा च सामवेदपरायणा नारसिंही नृसिंहस्य वक्षस्थलनिवासिनी सामे तिष्ठतु देवेशी पृथिव्यां दैत्यदारिणी सर्वेषां स्थावरादीनां जङ्गमानां सुरेश्वरी स्वेदज्योद्भिजाण्डजानां चरणां च भयादिकं विनाश्याप्यभिमतं च देही दक्षिणकालिके य इदं चार्गलं देवि यः पटेत् कालिकार्चने सर्वसिद्धिमवाप्नोति खेचरो जायते तु सः इति श्रीकाळी अर्गळस्तोत्रम्